व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य साम्प्रतं प्रथमयोः पुरुषवर्णः इति सूत्रस्य विषये विचारः प्रचलति। पूर्वदिने अयं विचारः सञ्जातः यत् एकः एव योगः भवतु, अत्र योगविभागः न भवतु। यद्यपि एकयोगस्वीकारे अत्र जशशोः इति पररूपप्रसङ्गः भवितुमर्हति, किन्तु सः दोषः तत्र नास्ति। यतोहि तत्र दीर्घाज्जसि च इति सूत्रे तत्र नादिच् इति सूत्रे इज् ग्रहणं तत्र ज्ञापकं भवति, यत् पररूपं तत्र न जायते। कारणमित्थमस्ति, अत्र नादिच् सूत्रे इज् ग्रहणं कृतं वर्तते। किमर्थम् इज् ग्रहणं कृतं वर्तते? यत् जस्सशोः तत्र इचि परे पूर्वसवर्णदीर्घः न भवतु। यदा इच् नोच्यते तर्हि जशशोः पररूपप्रसङ्गः स्यात्। यद् इच् ग्रहणं तत्र वर्तते तद् ज्ञापयति यत् जस्सशोः पररूपं न भवति। प्रश्नः भवति, अत्र इज् ग्रहणस्य ज्ञापकत्वं कथं भवति, कथं कृत्वा ज्ञापकं वर्तते? तदा उच्यते इज् ग्रहणस्य प्रयोजनम् एतदेव वर्तते यद् वृक्षाः पृक्षाः वृक्षान् प्लक्षान् इत्यादौ तदा वृक्षस्तात् जस् विभक्तौ परे एवं शस् विभक्तौ परे अनुबन्धलोपे सति वृक्ष अस् प्लक्ष अस् प्लक्ष इत्यवस्थायां यदा पररूपं स्यात् तर्हि इज् ग्रहणम् अनर्थकं स्यात्। यतोहि इज् ग्रहणम् एतदर्थमेव कृतं वर्तते यत् प्रथमो पुरुषवर्णः इति सूत्रेण पुरुषवर्णस्य प्राप्तिः स्यात्, तस्य निषेधः नादिच् सूत्रेण स्यात्। यदा इज् ग्रहणं न क्रियते तर्हि अत्र यदा पररूपं स्यात् तत्र प्रथमो पुरुषवर्णः इति सूत्रं प्रबाद्य तदा पुरुषवर्णदीर्घस्य प्राप्त्यभावात् अत्र नादिच् इति सूत्रेण निषेधविधानमपि व्यर्थमेव स्यात्। अतः यद् इज् ग्रहणम् अत्र क्रियते तेन ज्ञाप्यते यत् जस् शसि च परे पररूपं न भवति, एवं रूपेण तस्य ज्ञापकता सिद्ध्यति। तदा अत्र उच्यते भवतु नाम भवतः कथनम् एतद् वर्तते यत् जससो यत् पररूपं भवति तस्य वारणार्थम् अत्र इज् ग्रहणं वर्तते, किन्तु एतद् ज्ञापकं तथा न भवितुमर्हति। कारणमित्थं वर्तते, नादित्यत्र इज् ग्रहणं तत्र व्यर्थमेव नास्ति। कथं व्यर्थं नास्ति? यतोहि तस्य दीर्घाज्जसि च इति सूत्रे इच् इत्यस्य तत्र अनुवर्तनं भवति। तेन दीर्घात् जस् इचि च परे पुरुषवर्णदीर्घस्य निषेधः इति तत्र जायते। अतः तत्र अनुवृत्त्यर्थं वर्तते, अतः तस्य व्यर्थता नास्ति। व्यर्थताभावात् तत्र तस्य ज्ञापनमपि न स्यात्, यतोहि व्यर्थं सद् विधि ज्ञापकं भवति। अत्र व्यर्थमेव नास्ति, तर्हि ज्ञापकत्वं कथं भवितुमर्हेत् इति प्रश्नः उदेति। एतद्विषये अत्र भाष्यकारः कथयति यदि उत्तरार्थम् एतस्य प्रयोजनं वर्तते तर्हि इज् ग्रहणं दीर्घाज्जस्य इत्यस्मिन्नेव सूत्रे करणीयं भवेत्। अत्र कथं कृतं वर्तते? अतः यद् उत्तरार्थं तर्हि तत्र यदि उत्तरार्थम् अत्रापि करणीयं स्यात्, अत्र न कृत्वा तत्र कृतं स्यात् तर्हि ईदृशी स्थितिः न भवितुमर्हति। अतः यहापि तर्हि क्रियमाणं यदुत्तरार्थं तन्न ज्ञापकं भवति। एवं
पुनः प्रश्नः भवति यद् उत्तरार्थम् एतत् स्यात् अयम् इज् ग्रहणं कुर्वीत नापि जस् ग्रहणम्, अत्र इज् ग्रहणं कुर्वीत जस् ग्रहणं न कुर्यात्, तदा एतावत् अयं कथ्यते पूर्वसदीर्घाच्छसि पूर्वसवर्णदीर्घा भवति, दीर्घाच्छसि पूर्वसवर्णदीर्घा भवति, एतदेव सूत्रं स्यात्। अर्थात् दीर्घात् शशि परे पूर्वपरेव स्थाने पूर्वसवर्णः भवति, केवलं शशि विषये एव एतत् सूत्रं स्यात्। अतः तन्नियमार्थं भवति दीर्घाच्छस्येव नान्यत्र, दीर्घाच्छसि परे एव पूर्वसवर्णदीर्घः भवति, अन्यत्र न भवति, एवं तर्हि स्यात्। किन्तु एवं यत् लघीयान्यासः कृतः तेन लघीयस्य न्यासेनैव कार्यसिद्धिः भवितुमर्हेत्, तथापि यत् इज् ग्रहणं करोति तेन शास्त्रकारः ज्ञापयति जस्सशोः पररूप न भवति, एवम् अत्र प्रकल्पितम्। अत्र भाष्यकारः अथवा पुनरस्तु योगविभागः इति वक्ति। यद्यपि योगविभागस्य पूर्वं खण्डनं कृतं वर्तते, यत् अत्र योगविभागस्य आवश्यकता नास्ति। पुनः अत्र मध्ये अस्तु तर्हि एकयोगः इति कथनेन योगस्य तत्र एकयोगस्यैव समर्थनं कृतं भाष्यकारेण, तर्हि तद्विषये एकयोगविषयेपि ये दोषाः ते अत्र दत्ताः। पुनः अत्र कथयति दोषां परिहारेपि अथवा पुनरस्तु योगविभागः। अत्र भाष्यकारः पूर्वं ये दोषाः योगविभाग स्वीकारे कथिताः तान् स्मारयति। योगविभागः अन्यशास्त्रनिवृत्त्यर्थं चेत् अमि अतिप्रसंगः इति दोषः पूर्वम् उद्भावितः योगविभागविषये, तदेव स्मारयति। योगविभागः अन्यशास्त्रनिवृत्त्यर्थश्चेत् अमि अतिप्रसंगः, अम विषय अतिप्रसंगः स्यात्। कथं तदा उच्यते तत्र दोषः नास्ति, नैष दोषः। अम्यपि योगविभागः करिष्यते, अर्थात् अमि पूर्वः इत्यत्रापि योगविभागः भवति। अमि इत्येकः योगः, अम् इत्येकः योगः, पूर्वः इति द्वितीयः योगः। तर्हि अर्थः कः स्यात् अमि इति योगविभागस्य? तदा उच्यते अमि यदुक्तं तन्न भवति, अर्थात् अमि परे यत् पूर्वसवर्णदीर्घादिकार्यम् उक्तं तन्न भवति। ततः पूर्वः इति वर्तते, पूर्वः इति भागः कथयति योगविभागः, तत्र पूर्वश्च भवति, अर्थात् अवर्णात् अमि परे तत्र अवर्णात् एव नास्ति, अमि परे तत्र अकः अमि परे, अकः इत्यस्य अनुवृत्तिर्भवति, तो अकः अमि परे पूर्वपरयोः पूर्वरूपेकादेशः स्यात्। पूर्वः इत्यस्य तत्र तात्पर्यं भवति योगविभागस्य। पुनः अत्र प्रश्नः भवति यद्युच्यते नकाराभावश्च तस्मात् इत्यनन्तरनिर्देशात् इति एकः दोषः अपरः उत्थापितः, यत् नत्वस्य च अभावः स्यात् वृक्षान् प्रक्षान्। यतो हि वृक्षशस् प्लक्षशस् अत्र अकारस्य शकारसीत् संज्ञायां जातायां वृक्ष अस्पृक्ष अस् इत्यवस्था यदा भवति, तदा यदा प्रथमेव पूर्वसवर्णे दीर्घः न स्यात्, तर्हि तत्र अत्र अतो गुण इति सूत्रेण पररूपं स्यात्। पररूपे सति पूर्वसवर्ण दीर्घात् परः सकारः न स्यात्, तर्हि नकारः न स्यात्, तर्हि वृक्षान् प्रक्षान् इति रूपसिद्धिः न स्यात् इति तत्र कल्पितं। तद्विषये अत्र उच्यते यत् योगविभागे अयं दोषः आपतति, नकाराभावश्च तस्मात् इत्यनन्तरं निर्देशात् इति वार्तिकम् अत्र संस्मारितं भगवता भाष्यकारेण। तद्विषये उच्यते कः पुनः अर्हति तस्मात् इत्येतनन्तरं योग निर्दिष्टुम्, अर्थात तस्मात् इत्यनेन अनन्तरं योग निर्देष्टुं कः पुनः अर्हति, कस्य निर्देशः अत्र करणीयः स्यात् इति प्रश्नः उदेति। एवं किल प्रतिनिर्दिश्यते, तस्य प्रतिनिर्देशः भवति तस्मात् इत्यस्य पूर्वसवर्णदीर्घात् इत्येव अर्थः।
पूर्वसवर्ण दीर्घात् परः यः षत्सकारः तस्य न भवति इत्युच्यते। उच्यते तच्च न प्रतिनिर्दिश्यते तत्र। एवं प्रतिनिर्दिश्यते तस्मात् अकः दीर्घात्, केवलं दीर्घात् पूर्वसवर्ण दीर्घात् एवं नास्ति। अकः दीर्घात् अर्थात अकः पूर्वसवर्ण दीर्घात् परः यः षत्सकारः तस्य न भवति। एवं रूपेण तस्य अर्थः करणीयः। अथवा तस्मात् प्रथमयोः दीर्घात् अथ एवमेव अर्थः क्रियते। कः अर्थः? तस्मात् अर्थात पूर्वसवर्ण दीर्घात् परः यः षत्सकारः तस्य न भवति। एवं अर्थः अत्र करणीयः। अत्र प्रदीपकारस्यापि किञ्चित् कथनं वर्तते। प्रथमयोः इति योग विभागेन अत्र दीर्घत्वं स्यात् अमि पूर्वः इत्यत्र अमि इति योग विभागेन तस्य निषेध विषये अत्र चिन्तनम् अर्थात् तत्रापि तथा भवति। तस्मात् अको दीर्घात् अर्थात एकया बुद्ध्या अकस्थानिक त्रिसूत्री विहितः दीर्घः परामृश्यते। त्रिसूत्री विहितः तात्पर्यम् एतस्य किं वर्तते? प्रथमयोः पूर्वसवर्णः अकः सवर्णे दीर्घः अत्र प्रथमयोः तत्र यः अत्र प्रथमयोः पूर्वसवर्णः इत्यत्र यः योग विभागः अस्माभिः उच्यते तेन योग विभागेनापि तथा भवितुमर्हति। अनया रीत्या त्रिसूत्री इत्यस्य कथनम् अत्र वर्तते। त्रयाणां सूत्राणाम् अनेन स्थितिः आयाति। अत्र यतोहि अत्र प्रथमयोः पूर्वसवर्णः इत्यत्र यः योग विभागः कृतः आसीत् स वर्तते प्रथमयोः पूर्वसवर्णः अम् इति एकः योगः, पूर्वः इति अपरः योगः। एवं रूपेण तत्र प्रतिकल्पितः स्यात् यस्य विषये पूर्वम् उक्तमेव अस्ति। तद्विषये अत्र उच्यते। अत्र अथवा यत् उक्तं वर्तते अथवा तस्मात् प्रथमयोर्दीर्घात्, अत्र किम् अत्र तस्य तात्पर्यं वर्तते तद्विषये अत्र कैयटः कथयति। अकः सवर्णे दीर्घः इत्यनेन विहितस्य दीर्घस्य अनर्थकः परामर्शः इति मत्वा अथवा इत्युक्तम्। अर्थात् अकः सवर्णे दीर्घः इत्यस्य ग्रहणम् अत्र नास्ति, अपि तु प्रथमयोः पूर्वसवर्णः इति सूत्रेण यः दीर्घः वर्तते तस्यैव ग्रहणं वर्तते। तो प्रथमयोः इत्येवं यो विहितः दीर्घः सः परामर्श्यते सूत्रद्वय विषये तदा नत्वं सिद्ध्यति। अर्थात यावत् प्रथमयोः पूर्वसवर्णे दीर्घः इति सूत्रेण दीर्घः नास्ति तावत् तस्मात् छसो नः पुंस् इति सूत्रेण अत्र दीर्घः न भवितुमर्हति। भवतु नाम एतद्विवेचनम्। अग्रे तावत् अत्र भाष्यकारः कथयति योग विभाग विषये दोषाः अत्र दत्ताः यद्यपि तेषां समाधानमत्र कृतं वर्तते तथापि अत्र एकः एव योगः अस्माभिः पुनः अङ्गीक्रियते। पुनरस्तु अन्येकः योगः अर्थात् प्रथमयोः पूर्वसवर्णे इत्यत्र तु एकः योगः भवत्येव, अमि पूर्वः इत्यत्रापि एकः योगः भवति, यत्र योग विभागः न भवति। तदा उच्यते भवानेव पूर्वं कथितवान् यत् योग विभागो अन्य शास्त्र निवृत्त्यर्थश्चेत् अमि अतिप्रसंगः। योग विभागः अन्य शास्त्र निवृत्त्यर्थः यदि वर्तते तर्हि अम्य विषये अत्र प्रसंगः स्यात् अमि पूर्वः इत्यत्र। अतएव अत्र योग विभागः अत्र क्रियते। भवान् कथयति योग विभागः अत्र न करणीयः, एक एव योग करणीयः। उच्यते नैष दोषः, अत्र दोषः नास्ति। कथं? मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान्। अर्थात मध्ये ये अपवादशास्त्र विशेषाः पठिताः भवन्ति ते स्वस्मात् पूर्वान् विधीन् बाधन्ते उत्तरान् विधीन् न बाधन्ते। अत्र योग विभागः यः वर्तते सः केवलम् अत्र अतोगुणिति पररूपमेव बाधिष्यते, अमि पूर्वः इति पूर्वरूपत्वं न बाधिष्यते। तदा उच्यते अत्र यथा मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् इति या परिभाषा वर्तते तथैव पुरस्ताद् अपवादाः उत्तरान् विधीन् बाधन्ते अन्तरान् विधीन् बाधन्ते नोत्तरान् इत्यपि अत्र वर्तते। अत्र किं करणीयम्?
तदा उच्यते नार्थः एकेनापि योग विभागेन, अर्थात एकेनापि योग विभागेन अत्र प्रयोजनं नास्ति, अर्थात न कश्चन अत्र योग विभागः स्वीकरिष्यते, अर्थात पूर्वः इत्यत्रापि न करिष्यते, अथ च प्रथमो पुरुषवर्णः इत्यत्रापि न योग विभागः करिष्यते। अतएव उच्यते न अर्थः एकेनापि योग विभागेन। कथं? पुरस्तात् बाधाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति परिभाषा स्वरूपं वर्तते। पूर्वस्तात् बाधाः पूर्वं पठिताः ये बाधाः ते अनन्तरान् अव्यवहितान् विधीन् बाधन्ते नोत्तरान् उत्तरान् विधीन् केवलं न बाधन्ते। तो इति परिभाषया एतत् यत् पररूपं तत् केवलम् अकः सवर्ण दीर्घस्यैव बाधकः भवति, प्रथमयोः पूर्वसवर्णः इति प्राप्तस्य दीर्घस्य अपवादः न भवति इति ज्ञातव्यं वर्तते। यतो हि मध्ये पठितः अयम् अपवादः सः केवलम् अत्र अतो गुणे इति पररूपं, सः केवलम् अतो गुणे इति पररूपं केवलम् अकः सवर्णे दीर्घस्य दीर्घः इति सूत्रस्यैव बाधकः भवति, एतस्य बाधकः न भवति, अनन्तरान् विधेः बाधकः न भवति। नोत्तरान् अनन्तरान् विधीन् बाधन्ते नोत्तरान् अनन्तर विधेः तो अनन्तरं विधिः कः वर्तते? अकासवर्ण इति दीर्घविधिः, न तु प्रथमो पूर्वसवर्णः इति दीर्घविधिः। इति एतस्य बाधकः न भविष्यति। इत्थम् अत्र प्रतिपादितम्। अत्रापि कैयटस्य किञ्चित् कथनं वर्तते। कैयटः अत्र कथयति न्यायश्चायं न तु वचनम्, अयं न्यायः एतत् सूत्रं नास्ति। न तु वचनं न अर्थात् वार्तिकं सूत्रवचनं वा नास्ति इत्यर्थः। तद् वक्ष्यति। एतस् विषये अग्रे विचारः भविष्यति। कः वक्ष्यति? भाष्यकारः। किं वक्ष्यति? यद् एतत् अस्ति इति, यद्येतत् अस्ति इत्येवं रूपेण अन्यत्र कथितं वर्तते, तद् वक्ष्यति इत्यनेन। न हि वचनस्य असत्ता संभावना, वचनस्य असत्ता संभावना नास्ति। न्यायस्तु क्वचित् आश्रीयते इति युज्यते वक्तुं, न्यायस्य क्वचित् आश्रयणं क्रियते एव तत्र तस्य उपयोगः भविष्यति। अग्रे यत् कथनं वर्तते भाष्यकारस्य, तत्र कथनं वर्तते अत्र यत् यद्येतदस्ति, यद्येतदस्ति मध्ये बाधाः पुरस्तात् बाधाः इति एतद्विषये उच्यते। यद्येतदस्ति का तात्पर्यं किमस्ति? यदा बाध्यानि लक्षणानि भेदेन अपेक्षन्ते, बाध्यानि लक्षणानि यानि लक्षणानि बाध्यन्ते तानि लक्षणानि यदा भेदेन उपयोक्ष्यन्ते, भेदेन तेषां यदा उपयोगः भवति तदा क्रम व्यतिक्रमे हेत्वभावात् पूर्वविज्ञात बाध्य विषय लाभाद् वा, यदा बाध्यानि लक्षणानि यानि लक्षणानि बाध्यानि येषां बाधनं भवति तानि बाध्यानि लक्षणानि भवन्ति, तानि भेदेन अपेक्षन्ते, तेषां तत्र भेदेन अपेक्षा भवति, अभेदेन न भवति, तदा क्रम व्यतिक्रमे हेत्वभावे, क्रम व्यतिक्रमे तदा क्रमस्य यदा व्यतिक्रमः भवति तस्मिन् समये हेत्वभावात् हेतोरभावात् पूर्वविज्ञात बाध्य विषय लाभात् वा, पूर्वविज्ञात बाध्य विषयस्य चेत् लाभः अपि स्यात्, तदा मध्ये अवादाः इति न्यायस्य प्रवृत्तिः वर्तते। साम्प्रतं पुरस्तावादाः इत्यस्य आश्रयणं क्रियते। यदा तु लक्षणसमुदायः बाध्यत्वेन अपेक्षते तदा तस्य एकत्वात् नास्त्येतन्मध्ये अपवादाः, तत्र पुरस्तावादाः इत्यस्यापि आवश्यकता न वर्तते। अतः उभयोः परिभाषयोः तत्र उपयोगः न भवति। ये कदा यदा तु लक्षणसमुदायः बाध्यत्वेन अपेक्षते, एवं एतस्य समाधानं कैयटेन कृतम्। अग्रे तावत् पुनः उच्यते दीर्घविधायकम् एकं शास्त्रं वर्तते सप्तमाध्याये अष्टाध्याय्यां। किं च तत् शास्त्रम्? अतो दीर्घो यञ् इति शास्त्रं वर्तते। तदनन्तरं सुपि च इत्यपि शास्त्रं वर्तते। ततः अपरं सूत्रं वचने बहुवचने झल्लेत् इति सूत्रं वर्तते। ततो वक्ष्यामि बहुवचने इति।
तर्हि अर्थः का भवति बहुवचने अतः दीर्घो भवति अर्थात बहुवचने परे यादौ बहुवचने परे अदन्तस्य अंगस्य दीर्घा भवति इत्यर्थः भवति। ततः अत्र बहुवचने झल्येत इति झल्येत इति योगः वर्तते अर्थात एकारश्चापि भवति बहुवचने झलिति परे एकारः भवति तेन तत्र किं भवति तत्र एकारः एव प्रवर्तते। इहापि तर्हि प्राप्नोति वृक्षाणां प्रक्षाणाम् इत्रापि एकारः स्यात् कथं यथा वृक्ष आम् इति वर्तते ह्रस्य नद्यापि नुटि सूत्रेण नुडागमः क्रियते वृक्षनाम इति भवति। अत्र झलादि बहुवचने नाम इति परे भवति यतो झल् प्रत्याहारे अत्र क्षम्यताम् अत्र एवं भवति बहुवचने झल्येत अत्र एकारस्य प्राप्तिः केवलं बहुवचने सति झल्येत अत्र केवलं झलादौ बहुवचने परे एव न स्यात् केवलं बहुवचने परे तदा वृक्षनाम इति भवति अत्रापि तस्य प्रसंगः स्यात् इहापि तर्हि प्राप्नोति वृक्षाणां प्रक्षाणाम् उच्यते तत्र को दोषः दीर्घत्वे कृते ह्रस्वास्य नुट् न प्राप्नोति दीर्घ यदा दीर्घः स्यात् तत्र नुडागमः न स्यात् यतोहि अत्र नामि इति तत्र नामि इति यदा उच्यते वृक्षनाम इति तो यादौ प्रत्यये परे अत्र अतो दीर्घो इत्यनेन सूत्रेण दीर्घः स्यात् वृक्षानाम इति स्यात् तदा अत्र ह्रस्व वृक्षा आम इति स्यात् तदा अत्र ह्रस्वास्य नुट् न प्राप्नोति। पुनः शृण्वन्तु तावत् एकारस्य बहुवचने झलि परि एकारः भवति तर्हि इहापि अत्र स्यात् वृक्ष आम इत्यवस्थायाम् अत्रापि अत्र बहुवचने एकारस्य आपत्तिः स्यात् तत्र को दोषः दीर्घत्वे कृते ह्रस्वास्य नुट् न स्यात् तत्र पुनः अत्र विचारयति यत् अत्र एवं पूर्वं निश्चीयताम् अत्र भवतः करणीयं किमस्ति तदा उच्यते दीर्घत्वं क्रियताम् यदा दीर्घत्वं क्रियेत तर्हि नुटः प्राप्तिर्न भवितुमर्हति दीर्घात् पुरः नुट् न भवति तर्हि अत्र दीर्घत्वस्य नुट् न प्राप्तु तर्हि इदमेव अत्र विचारणीयं दीर्घत्वं क्रियतां नुट् इति किमत्र कर्तव्यं भाष्यकारः कथयति परत्वात् दीर्घत्वं करणीयं तदा उच्यते नित्यं खल्वपि दीर्घत्वं दीर्घः परहोपि वर्तते नित्योपि वर्तते नित्यः विधिः कः भवति कृताकृत प्रसंगी विधिर्नित्यं यः पूर्वस्य कृते प्राप्नोति अकृते प्राप्नोति स विधि नित्यः विधिः भवति। एवं रूपेण अत्र कृतेपि नुटि प्राप्नोति अकृतेपि नुटि दीर्घः प्राप्नोति तदा उच्यते नित्यत्वात् परत्वात् च दीर्घे कृते ह्रस्वाश्रयो नुट् न प्राप्नोति यदि पूर्वं दीर्घः स्यात् तर्हि ह्रस्वाश्रयः नुट् न स्यात् अर्थात् ह्रस्वनद्यापो नुटि सूत्रेण नुटः आगमः न स्यात् इत्तात्पर्यम् अत्रोच्यते। एवं तर्हि आत् ग्रहणम् इहापि प्रकृतम् अनुवर्तते आत् इत्यस्य अत्रापि अनुवृत्तिर्भवति को प्रकृतं कस्मात् सूत्रात् तत्र आतिस्य अनुवृत्तिर्भवति तदा उच्यते आज्जसे रसुख इति सूत्रात् अत्र आत् इत्यस्य अनुवृत्तिर्भवति तेन किं स्यात् तेन कृतेपि दीर्घत्वे नुट् भविष्यति दीर्घे कृतेपि अत्र नुट् भविष्यति यतोहि अवर्णात् परः अत्र नुडागमः स्यात् एवम् उच्यते। तो इत्थम् एतस्य विषये चिन्तने सति अग्रे तत्र प्रश्नः भवति ह्यापि तर्हि प्राप्नोति कीलालपां शुभयाम् अत्रापि स्यात् तदा उच्यते अत्र न भवितुमर्हति कथम् आतो लोपः अत्र बाधकः भविष्यति अत्र आतो लोपः चेत् आकारस्य लोपस्य प्राप्तिः स तस्य बाधकः भविष्यति। पुनः प्रश्नः भवति अरे किं करणीयम् अत्र इदं ये सम्प्रदार्यं लोपः क्रियतां नुडिति अत्र लोपः विधानं पूर्वं भवतु अथवा नुडागमः भवतु उच्यते परत्वात् नुडागमः भवति एवं तर्हि ह्रस्वनद्यापो नुट् इत्यत्र आतो धातोः इत्यातो लोपः सम्बन्धम् अनुवर्तिष्यते तो लोपसम्बन्धे सत् तत्र लोपः भवति। एवं रूपेण अत्र एतस्य सूत्रस्य विषये महान् विचारः भगवता भाष्यकारेण कृतः वर्तते अत्र कैयटग्रन्थोऽपि अत्र विचारणीयः
अत्र सप्तमे इत्युक्तम, सप्तमे अध्याये सप्तमे योग विभाग करिष्यते अर्थात ततो दीर्घो यय इति सप्तमाध्याये सप्तमाध्यायस्य तृतीय पादस्य तत्र एकाधिकशततमं सूत्रं वर्तते। अतो दीर्घ इति सूत्रं सप्तमाध्यायुक्तं वर्तते, अतएव सप्तमे इत्युक्तं। तेन वृक्ष अस् इत्यवस्थायाम् अत्र पूर्वेण दीर्घविधानात् पररूपाभावात् अत्र जसि परे अकाशवर्णे दीर्घ इति दीर्घा भवति, अनन्तरं शशि परे प्रथमे उसवर्णः इत्यनेन स्वगृहे एव तत्र तद्विषये अत्र कल्पितम्, अर्थात् अत्र तस्य विषयस्य प्राप्तिर्भवति बहुवचनविषये। तो वृक्ष अस् इति ईसते दीर्घविधानात् पररूपाभावात् जस् सवर्ण दीर्घ इत्यस्य प्राप्ति स्यात्। शशि तो पूर्वप्रथयो पूर्वसवर्णा दीर्घस्य इति प्राप्ति स्यात्। तत्र एवं तत्र स्थिते सति अत्र निर्णयः क्रियते यत् अत्र योग विभागः करिष्यते। एवं तर्हि इत्यत्र अकारेण च अणत्वात् आकारः गृह्यते इति तात्पर्यं। कीलालपानाम् इत्यत्र किमस्ति? कीलालं पिबति कीलालपा, ह्रस्वो नपुंसके इति ह्रस्वा स्यात्, तेन कीलालप आम् इत्यवस्थां ह्रस्वनद्यां नुटि कृते दीर्घे सकृते सति कीलालपानाम् इति भवति। तद्विषये अत्र उच्यते ह्रस्वो नपुंसके ह्रस्वत्वे बहुवचने दीर्घत्वे कृते आतो धातुः इत्यधिकारात् आकारस्य लोपप्रसंगः इति अत्र चिन्तनं वर्तते। एवं एतस्य सूत्रस्य विषये भूयान् विचारः सञ्जातः। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।